ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्ण परमात्मने नमः भृगभृगुमुनिमोहिनं वरीषादिवृत्तेषयि तव हि महत्त्वं सर्वशर्वादिजैत्रं स्थितमिह परमात्मन् निष्कलावाभिन्नम् किमपि यदवभादं तत्तिरूपं तवैव मूर्तित्रयेश्वर सदाशिव पञ्चकं यल् प्राहुः परात्मबुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्तिगतनं तव धातादु सत्त्वविरलो रजसैव पूर्ण सत्त्वोत्कटत्वमपि शास्तितमो विकारच्चेष्टादिगं च तव शङ्करना तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां शौवात्मनापि खलु सर्वमयत्वखेदो शंसन्ध्युपासनविधौ तदपि स्वदस्तु त्वच्चूमित्यदि दृढं बिहुनः प्रमाणम् श्रीशङ्करोऽविभगवान् सकलेषु तावत् त्वामेव मानयदि यो न हि पक्षपादि तुन्निष्टमेव नाम सहस्रगादि व्याख्यन् भवन् स्तुतिवरं च गदिं गद्वन्द्वे मूर्तित्रयादिगमुवादरमन्त्रशास्त्रस्यादौ कलाय सुषमम् सकलेश्वरम् त्वाम् ध्यानञ्च निष्कळमसौ प्रणवेखरुक्त्वामेव तत्र सगलं निजगादनान्यम् समस्तसारे जराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागत परं पदं ते कथितं न शूलिन यद्भ्रामकल्प इह भागवदद्वितीयस्कन्दोदिदं पपुरनावृतमेष That's <coughs>